नारायण परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशं तदेव कवचं मम। नारायण परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशं तदेव कवचं मम। सहस्रशीर्षपुरुषो वेङ्कटेश्वरशिरोवतु प्राणेशः प्राणनिलयः प्राणरक्षतु मे हरिः। सहस्रशीर्षपुरुषो वेङ्कटेश्वरशिरोवतु प्राणेशः प्राणनिलयः प्राणरक्षतु मे हरिः। आकाशराट् सुतानाथा आत्मानां मे सदावतु देवदेवोत्तमं पायाद्देहं मे वेङ्कटेश्वरः। आकाशराट् सुतानाथा आत्मानां मे सदावतु देवदेवोत्तमं पायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकार्येषु मङ्गं भजानिरीश्वरः। या पालयेन्मकं कर्म साफल्यं न प्रयच्छतु। सर्वत्र सर्वकार्येषु मङ्गं भजानिरीश्वरः। पालयेन्मकं कर्म साफल्यं न प्रयच्छतु। या एतत् वज्रकवचमभेद्यं वेङ्कटेश्वरः सायं प्रान्तं पटे नित्यं मृत्युन्तरति निर्भयः। या एतत् वज्रकवचमभेद्यं वेङ्कटेश्वरः सायं प्रान्तं पटे नित्यं मृत्युन्तरति निर्भयः। श्री वेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्।